6th class. I am from Mandira School. Om Shri Krishna Parabrahmane Namaha. Srimad Bhagavad Gita अधश्रेष्ठोऽध्यायः आत्मसंयमयोगः श्रीभगवानुवाच अनाश्रितकर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न च क्रियः यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव न ह्यसन्न्यस्य सङ्कल्पो योगी भवति कश्चन आरुरुक्षोर्जुनेर्योगं कर्मकारणमुच्यते योगारूढश्च तस्यैव शमः कारणमुच्यते यदा हिनेन्द्रियार्थेषु न कर्मसंसज्जते सर्वसङ्कल्पसन्न्यासी योगारूढश्च दोच्यते उत्तरेदात्मनात्मानः साधयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य आत्मैवात्मनाजितः अनात्मनश्च शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु सदा मानपमानयो ज्ञानविज्ञानधृतात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी शबलोष्टास्मकाञ्चनः सूर्यो मित्रायुदासीनः मध्यस्थदेशबन्धुषु साधुष्यति च पापेषु शमबुद्धिर्विशिष्यते योगी युजीत सततम् आत्मानं प्रशिस्तते एकाकीयतचित्तात्मा निराशीरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थितमासनमात्मनः नादुचितं नातिनीचं चैलाजिनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्जात् योगमात्मन् शुद्धयेत् समं कायशिरो ग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशां समवलोकयन् ॐ तत्तस्थिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगः 6ोऽध्यायः। Thank you.